सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। सङ्गीतं देशरक्षणाय अपि। भारतीयेतिहासस्य मध्यकाले चित्रदुर्गनामके संस्थाने सैनिककुटुम्बे जयसिंहः नाम कश्चित् आसीत्। सः खड्गादिभिः रणरङ्गे योद्धुं न इच्छति स्म। गाने वाद्यसङ्गीते च तस्य महती आसक्तिः। यदि युद्धमेव एषः न जानीयात् तर्हि दुर्गस्य विपत्काले सैनिकस्य पुत्रः सन् कर्तव्यं कथं निर्वहेत् इति चिन्तयन्तः गृहजनाः तस्य विषये असन्तुष्टाः। तदर्थं जयसिंहस्य उत्तरम् आसीत्, देशस्य रक्षणं न केवलं शस्त्रेण एव अपि तु सङ्गीतेनापि शक्यम्। अवसरे लब्धे सति तदहं निरूपयिष्यामि इति। एकदा दुर्गस्य उपरि आङ्ग्लेयानाम् आक्रमणं सञ्जातम्। दुर्गस्य स्वाधीनीकरणम् असाध्यम् आसीत्, यतोहि दुर्गः तु अत्यन्तं दुर्गमं दृढञ्च आसीत्। दुर्गस्य समीपम् आगमनम् अपि अशक्यम् आसीत्, यतः बाणहस्ताः वीराः तस्य रक्षकाः आसन्। अनेके वीराः सैन्यं प्रविष्टवन्तः। प्राणार्पणार्थं सिद्धे तस्मिन् वीराणां सैन्ये सञ्चारं कृत्वा साहसगीतानि श्रावयित्वा तेषु उत्साहं धैर्यं च पूरितवान् जयसिंहः। सैन्यं प्रवेष्टव्यम् इति बोधयन् सः बहून् तरुणान् सैन्यप्रवेशाय प्रेरितवान्। एतस्मात् दुर्गस्य सैन्यं द्विगुणितम् अभवत्। सर्वमिदं विज्ञातवद्भिः ब्रिटिश् सैनिकैः निगृहीतो जयसिंहः यदा उच्चाधिकारिणः सम्मुखम् आनीतः तदा उच्चाधिकारी अस्मत्सम्मुखे अपि गीतं गायतु इति आज्ञां कृतवान्। अनन्यगतिकतया जयसिंहेन एतत् अङ्गीकृतम्। अद्य रात्रौ एव दुर्गस्य मुखद्वारस्य पुरतः भवता गातव्यम् इति आदिशत् सः अधिकारी। जयसिंहः यदि दुर्गस्य पुरतः गीतं गायेत् तर्हि तत् आकर्ण्य अन्यत् सैन्यं साहाय्यार्थं समागतं स्यादिति मत्वा मुखद्वारम् उद्घाट्येत इति चिन्तनम् आसीत् तस्य आङ्ग्लाधिकारिणः। जयसिंहः एतत् झटिति एव अवगतवान्। अतः सः दुर्गसैन्यस्य जागरणाय गीतम् आरभत। तस्य तात्पर्यम् अवगच्छता दुर्गसैन्येन जागरणं प्राप्तम्। सैन्यं ब्रिटिश् सेनायाः उपरि शरवर्षणम् अकरोत्। एतस्मात् अनेके आङ्ग्लसैनिकाः आहताः अभवन्। एतत् लक्षितवान् कुपितः आङ्ग्लसेनापतिः किं गायति भवान् इति अपृच्छत्। यावत् जयसिंहः उत्तरं दातुम् उद्युक्तः तावता दुर्गस्य सैन्यं सम्पूर्णं जागरितं सत् ब्रिटिश् सेनां नाशयत्, युद्धस्य तीव्रताम् अवर्धयत्। दुर्गस्य सेनाधिपतिः उच्चस्वरेण अवदत्, परिवृत्य गम्यताम्, अन्यथा भवतां सर्वनाशः निश्चितः इति। अनन्यगतिकतया ब्रिटिश् सेना प्रत्यगच्छत्। जनाः जयसिंहं बहुधा अस्तुवन्।